विद्महे सत्यदेवाय धीमहि तन्नः सर्वः प्रचोदयात्। ओम शांति शांति शांति। यस सर। साईराम ऑल। ह्यः अस्माभिः अज्ञानस्य विचारः चर्चितः। तत्र अज्ञानं किम् इत्युक्तौ आवरणम् इति उक्तम्। आवरणम् इति उक्तम्। आवरणम् इत्युक्तौ कः अर्थः? कश्चन शैत्यकाले एकं ब्लाङ्केट् अधिकम् आच्छाद्य स्वपिति। किमर्थं? नास्ति चेत् शैत्यम् आगच्छति। तर्हि अन्यः कश्चन तस्य मित्रं प्रकोष्ठस्य अन्तः आगच्छति। अरे मम मित्रं कुत्र अस्ति इति पश्यति। द्रष्टुं शक्नोति वा? नास्ति। किमर्थम्? आच्छादितवान्। तत् किं? तद्वदेव यथा तादृशं यत्किञ्चित् आच्छादनकम् आच्छादितं वर्तते तद्वदेव आत्मानं चैतन्यमपि अज्ञानम् इति एकम् अथवा माया इति एका विशिष्टा शक्तिः आत्मानम् आवृत्य तिष्ठति इत्यर्थः। तर्हि तादृशम् अज्ञानं कथं सृजति इत्यादि विषये अग्रे चिन्तनम् इति उक्तम्। तत्र अज्ञानं मुख्यतया द्विविधम् इति उक्तम्। अज्ञानमेव द्विविधं। यतः अज्ञानं द्विविधम् अतः वयं किम् इति चिन्तयामः? आत्मा भिन्नः, वयं भिन्नाः इत्युक्तौ अनेकान्तवादः इत्यर्थः। सः भिन्नः, अयं भिन्नः, पुष्पं भिन्नं, प्राणिः भिन्नः इत्येवं भिन्नभिन्नरूपेण वयं जगतं पश्यामः। किमर्थम्? अज्ञानेन। तादृश अज्ञानमेव द्विविधरूपेण तिष्ठति। एकं तु व्यष्टि इति, अन्यत् अपरं तु समष्टिः इति। व्यष्टिः इत्युक्तौ अनेकम् इत्यस्य अर्थः भिन्नम् इत्यर्थः। समष्टिः इत्युक्तौ एकत्रितम् इत्यस्य अर्थः समस्तं मिलित्वा एकम्। उदाहरणार्थम् अग्रे पश्यामः। नेक्स्ट स्लाइड। अत्र पश्यन्तु। सि यथा वृक्षाणां समूहः। इदानीम् अस्माकं PU बिल्डिङ्ग् अस्ति एतत्। अस्य भवनस्य पुरतः लान् अस्ति, सस्यम् अस्ति, एकः वृक्षः अस्ति। सस्यम् अस्ति वा न वा? तत्र सर्वत्र हरिद्वर्णम् अस्ति। हरिद्वर्णम् अस्ति इति कृत्वा भवन्तः वनम् इति कथयन्ति वा? नास्ति। एतत् वनं न, उद्यानम् इति कथयितुं शक्यते। किमर्थं? तत्र उपवेष्टुम् आसनादिकं वर्तते। ज्ञातं? तद्वदेव यदि एकः एव वृक्षः अस्ति तर्हि तत्र वनम् इति न कथयामः। किं वदामः? वृक्षः इति वदामः। इदानीम् एवम् अस्ति। किमिदम्? अङ्गुली इति। एवम् अस्ति। किमिदं? मुष्टिः इति। तद्वदेव यदि एकः एव वृक्षः, एकः एव जलबिन्दुः, तत् जलबिन्दुः एकः अस्ति अथवा एकः वृक्षः अस्ति इति व्यपदेशः। व्यपदेशः इत्युक्तौ कथनम् इत्यर्थः इति वदामः। यदि अनेके वृक्षाः मिलित्वा, सहस्राधिकवृक्षाः मिलित्वा एकस्मिन् प्रदेशे ते सन्ति, सहस्राधिकाः वृक्षाः, तादृशः प्रदेशः उद्यानं वा, उद्यानम् इति वा, एकः वृक्षः इति वा, वृक्षद्वयम् इति वा न कथ्यते, परन्तु वनम् इति कथ्यते। वनम् इति वनं कथं वनम् इति अभूत्? तत्र कथं? हाउ दिस् वन हैपन्ड? अनेके वृक्षाः मिलित्वा एकं वनम् अभूत्। तद्वदेव अनेके जलबिन्दवः मिलित्वा किमभूत्? जलाशयः। तदेव क्षणशः पूर्यते श्लोकः अस्ति खलु, कणश्च किमपि सुभाषितमस्ति। एकः जलबिन्दुनिपातेन क्षणशः पूर्यते, क्रमशः पूर्यते घटः इति। जलबिन्दुः प्रथमबिन्दुः, द्वितीयबिन्दुः, एवं गत्वा घटः पूर्यते। तदानीं जलमस्ति इति। यदि एकः एव बिन्दुः अस्ति, जलं नास्ति इति वा किञ्चिदस्ति वा इति वदामः। इत्युक्तौ जलबिन्दुः अस्ति इत्यर्थः। तद्वदेव इदानीं यदि सर्वे अज्ञानं कथं भिन्नरूपेण वदामः, सः भिन्नः, सः भिन्नः, एषा भिन्ना इत्येवं चेत् व्यष्टि अज्ञानम् इत्यर्थः। सर्वमपि मिलित्वा ब्रह्माण्डं। ब्रह्माण्डम् इत्युक्तौ अज्ञानं वा ज्ञानं वा? किं? ब्रह्माण्डम् इत्युक्तौ अज्ञानं वा ज्ञानं वा? अज्ञानमेव खलु।
चैतन्यादेव आरब्धं मायया एव ब्रह्माण्डस्य आरम्भः। अतः ब्रह्माण्डः इत्युक्तौ ब्रह्माण्डे अहमस्मि, सः अस्ति, भवान् अस्ति, एषा अस्ति, अयं परिसरः अस्ति, भवनम् अस्ति, सर्वमपि अस्ति, परन्तु ब्रह्माण्डः इत्युक्तौ समष्टिः इत्यर्थः। इदानीम् इतोपि एकम् उदाहरणं वदामि। सत्यसाई ग्रामः वर्तते। किं वदामि? सत्यसाई ग्रामः इत्युक्तौ प्रेमामृतं भवनमस्ति खलु, तद्भवनं सत्यसाई ग्रामः वा? नास्ति। PUC भवनम् एतत् सत्यसाई ग्रामः वा? नास्ति। तर्हि किं तत्र तत्र अस्ति खलु आनन्दं, तद्वा सत्यसाई ग्रामः? नास्ति। अत्र किमपि हैस्कूल् बिल्डिङ्ग्, तदपि न। तर्हि एतत् सर्वं नास्ति चेत् सत्यसाई ग्रामः कुत्र अस्ति? एतत् सर्वं मिलित्वा सत्यसाई ग्रामः इति। तद्वदेव अनेकानि अज्ञानानि मिलित्वा समष्टिरूपेण ब्रह्माण्डः इति समष्टि अज्ञानम् इत्यर्थः। समष्टि यदा सर्वमपि मिलित्वा वदामः सत्यसाई ग्रामः इति। सत्यं सत्यसाई ग्रामः अपि तत्र सत्यं नास्ति। प्रेमामृतम् इति वा आनन्दमिति वा तत्रापि सत्यं नास्ति। सत्यम् अस्ति स्वामी इति सत्यम्। एतत् सर्वं किम् अस्ति? तत् सत्यम् असत्यम् इत्यर्थः। तद्वदेव चैतन्यम् इति तु सत्यं, ब्रह्माण्डः सर्वम् आवृत्य तिष्ठति खलु, सः तत् समष्टि अज्ञानं भिन्नरूपेण भूमिः, आकाशः, किं जलम् इत्येवं व्यपदेशः व्यष्टि अज्ञानम् इत्यर्थः। तावदेव विचारः। अतः अज्ञानं द्विविधम्, एकं तु समष्टिरूपेण समस्तरूपेण, अपरं तु व्यष्टिरूपेण इत्यस्य अयमर्थः भिन्नरूपेण इत्यर्थः। तर्हि किमर्थं समष्टिः व्यष्टिः इति भेदः इति प्रश्नः। किमर्थं भेदः इति अग्रे किमर्थं भेदः इत्युक्तौ समष्टि अज्ञानम् उत्कृष्ट उपाधितया किं शुद्धसत्त्वप्रधान सत्यं। समष्टि अज्ञानम् इत्यस्य कः अर्थः इति उच्यते? उत्कृष्ट उपाधितया। इदानीम् उपाधि इत्युक्तौ कः अर्थः इति वदामि। स्फटिकं जानन्ति खलु भवन्तः? स्फटिकं, शुद्धस्फटिकसङ्काशं, तदेव मणिः स्फटिकं। स्फटिकम् अस्ति, एकं बृहदस्ति स्फटिकं, तत् पार्श्वे तत् स्फटिकं, तस्य स्फटिकस्य वर्णः कः? श्वेतवर्णः नास्ति, वर्णः एव नास्ति प्रायेण। सत्यं खलु। इदानीम् अहं पश्यन् अस्मि दूरात्, किं प्रायेण रक्तवर्णीयम् इति पश्यामि। किमर्थं रक्तवर्णीयं तत् स्फटिकम् इत्युक्तौ स्फटिकस्य पार्श्वे एकं पुष्पम् अस्ति, रक्तवर्णीयं पुष्पम् अस्ति। अतः रक्तवर्णीयपुष्पस्य रक्तवर्णीयम् इति गुणः स्फटिके भासते, परन्तु स्फटिकः एव रक्तवर्णीयः न। ज्ञातं खलु? तद्वदेव भवन्तः स्फटिकमय अर्थः न, यत्किञ्चित् ग्लास् पीस् स्वीकुर्वन्तु, किमपि कलर् रूपेण दृश्यते, परन्तु तस्य वर्णः तदेव वा? नास्ति। पार्श्वे विद्यमान उपाधितया, उपाधिना कथं दृश्यते? भिन्नवर्णवत् भिन्नरूपवत् दृश्यते। उदाहरणार्थं जलं, जलस्य आकृतिः का? यदि भवन्तः घटे स्थापयन्ति घटस्य आकारः, यदि अन्यस्मिन् किमपि वेसल् मध्ये स्थापयन्ति तस्य आकारः, चषके स्थापयन्ति चषकस्य आकारः इत्येवमस्ति। तर्हि जलस्य आकारः आकृतिः का? नास्त्येव आकृतिः। यत्र यत्र स्थापयन्ति तादृश आकृतिः। तद्वदेव यदि स्फटिकस्य याथार्थेन वर्णः एव नास्ति, परन्तु भिन्नभिन्नपुष्पस्थापनेन एकवारं नीलपुष्पम् अतः नीलवर्णः, एकवारं रक्तपुष्पम् अतः रक्तवर्णः। तद्वदेव इदम् अज्ञानं चैतन्यस्य पार्श्वे स्थित्वा, इत्युक्तौ पार्श्वे इत्युक्तौ भिन्नतया इति न, चैतन्यम् आवृत्य तिष्ठति इत्यतः शुद्धसत्त्वप्रधान। चैतन्यम् इत्युक्तौ शुद्धसत्त्वं खलु, केवलं प्रकाशः, तत् आवृत्य तिष्ठति इत्यतः शुद्धसत्त्वप्रधान इति उच्यते। तावदेव। उत्कृष्ट उपाधि, उत्कृष्टः। चैतन्यम् इत्युक्तौ उत्कृष्टं, जीवः इत्युक्तौ निकृष्टम् अथवा अल्पज्ञः इत्यर्थः। उत्कृष्ट इत्युक्तौ हय्यर् इत्यर्थः, सुपीरियर् इत्यर्थः, उत्कृष्टः इति। तर्हि परब्रह्मणः उपाधिः, प्रश्नः अस्ति? नास्ति। परब्रह्मणः उपाधिः यदा भवति तदा उत्कृष्टं भवति। तर्हि अज्ञानमेव उत्कृष्टं किम् उक्तवन्तः भवन्तः इदानीम्? अज्ञानम् इत्युक्तौ सुपीरियर् इति। कथं सुपीरियर्? नास्ति नास्ति, अज्ञानं सुपीरियर् इत्यर्थः अथवा अज्ञानमेव उत्कृष्टम् इत्यर्थः न, परन्तु परब्रह्मणः तस्य मुख्यस्य चैतन्यस्य उपाधित्वेन तिष्ठति इत्यतः
किम् उत्कृष्टम् इति कथ्यते। इदानीं कथम्, एकः प्रश्नः भवन्तः जानन्ति सर्वेपि, शिवः अस्ति, इदानीम् अस्माकं होमहवनादिकं भवति खलु नवरात्रिसमये, तदानीं तत्र शिवस्य कृते भवन्तः पुष्पहारम् अर्पयन्ति वा सूत्रम् अर्पयन्ति वा? सूत्रम् अर्पयन्ति वा पुष्पहारम् अर्पयन्ति वा? किमर्थं सूत्रमस्ति तत्र? तद्वदेव इदमपि तत्र उच्यते खलु, सूत्रस्य तु पुष्पद्वारा सूत्रस्यापि शिवस्य पादस्पर्शः इति। तद्वदेव उपाधिः केवलम्, अज्ञानं तु केवलम् उपाधिरेव, परन्तु परमात्मनः उपाधिः इत्यतः अज्ञानस्यापि उत्कृष्टतया चिन्तयामः वयं, तावदेव। उत्कृष्टरूपचिन्तनं किमर्थं? परमात्मनः उपाधिः, परमात्मानम् अथवा आत्मानम् आवृत्य तिष्ठति इत्यतः। उदाहरणं तत्रैव उक्तमेव, स्फटिकस्य पार्श्वे विद्यमानः नीलः अथवा रक्तः पुष्पं, तत् पुष्पः नास्ति, पुष्पम् इति भवेत्। स्वनीलगुणं स्फटिके दर्शयत्, स्फटिकमपि नीलम् इव दर्शयति इत्यर्थः। तदेव स्वगुणं तत्र आरोपयति, तदेव अध्यारोपः, स्वगुणम् आरोपयति स्फटिके। तद्वदेव अज्ञानमपि आत्मनि स्वगुणान् आरोपयति। कीदृशगुणान्? सृष्टिस्थितिलयादिकगुणान् आरोपयति। तस्य तु किं, गुणवर्जितः सः तिष्ठति, अज्ञानस्य आवरणेन सः सृष्ट्यादिकं करोति इत्यर्थः। चैतन्यमेव करोति सृष्टिं, परन्तु यदि चैतन्यं तिष्ठति तद्वदेव, तदानीं सृष्टिः न भवति। यदा अज्ञानेन सह अज्ञानम् आवृणोति तदानीं सृष्टिः भवति इत्यर्थः। तथा अज्ञानं ब्रह्मण उपाधि। अस्तु, यस्सर्वज्ञः सर्वविद् यस्य ज्ञानमयं तपः तस्मादेतद् ब्रह्म नाम रूपमन्नं च जायते। यः सः आत्मा इति उक्तं खलु, कः सः इत्युक्तौ सः सर्वज्ञः सर्ववित्, यस्य ज्ञानमयं तपः, तस्य तपः एव ज्ञानमयं। तस्य तपः इत्युक्तौ भिन्नरूपेण उपविश्य तपः करोति इत्यादिकं नास्ति, तस्य ज्ञानमेव तपः, तावदेव। ज्ञानस्वरूपः सः आत्मा अथवा ज्ञानस्वरूपं तच्चैतन्यम् इत्यर्थः। तस्मात् ब्रह्मणः सकाशात् एतत् सर्वम् इदं जगत् रूपम् अन्नं च जायते। रूपम् अन्नं सर्वमपि तस्मादेव जायते। तर्हि कथम् इत्युक्तौ मायया सः आवृणोति इत्यतः। मायया, तस्य माया विल कवर हिम, that is why all this the सृष्टि will happen, that is the understanding. एतदेव चैतन्यम् अंतर्यामी जगत्कारणम् अव्यक्तम् इत्यादि पदैः उच्यते। इदमेव चैतन्यम् अथवा अयमेव आत्मा अंतर्यामी सर्वत्र वर्तते, जगतः कारणम् अव्यक्तं, व्यक्तः नास्ति सः अव्यक्तरूपेण अस्ति इत्यादि पदैः तमेव आत्मानं कथयामः इत्यर्थः। अग्रे इदानीम् ईश्वरः इति नूतनं पदम् अस्ति। इदानीम् ईश्वरः इति एतावत्पर्यन्तं न उक्तं मया, इदानीम् अस्ति ईश्वरः इति। एकः प्रश्नः, स्थूलशरीरस्य देवता विश्वः, सत्यं खलु? तदानीं माण्डुक्य उपनिषत् सम्बद्धते उक्तमासीत्। स्वप्नशरीरस्य अभिमानी अस्ति तैजसः, सुषुप्तिस्थानस्य अस्ति कः? प्राज्ञः। तद्वदेव तत् कथं मयि अस्ति सः, मम स्थूलशरीराभिमानी विश्वः, मम सूक्ष्म इत्युक्तौ स्वप्नशरीरस्य अभिमानी देवता अस्ति तैजसः, मम सुषुप्ति अवस्थायाम् अस्ति प्राज्ञः। तद्वदेव भवति अथवा एतस्याम् एवं सर्वेषु तथैव। किमर्थं? व्यष्टिरूपेण अहं भिन्न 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 प्रत्येकस्मिन् यदा वदामः तदानीम् एवं विश्वः पुनश्च तैजसः प्राज्ञः इति रूपेण वदामः। यदा ब्रह्माण्डस्य समग्रस्य विश्वस्य वदामः, विश्वस्य अथवा समग्रस्य ब्रह्माण्डस्य सुषुप्तिस्थानीया देवता ईश्वरः इति कथ्यते। अन्यत् सर्वं किं कथ्यते इति अग्रे आगच्छति। ईश्वरः इज इक्वल टू प्राज्ञा। प्रत्येकस्मिन् शरीरे प्राज्ञः, ब्रह्माण्डे ईश्वरः इत्युक्तौ व्यष्टिशरीरे प्राज्ञः, समष्टिशरीरे ईश्वरः इति कथ्यते। केवलं व्यपदेशमात्रेण नाम भिन्नमस्ति तावदेव, परन्तु आत्मा एव। तादृशपदैः कथ्यते इत्यर्थः। ईश्वरस्य इयं समष्टिः अथवा इदमज्ञानम् अखिलकारणम् इत्यतः कारणशरीरम् इति उच्यते। कारणशरीरम्, अस्य जगतः सर्जने कारणीभूतः सः ईश्वरः, सः एव हिरण्यगर्भः इत्यादि पदेन व्यपदिश्यमानः ज्ञातं। तेन इदं जगत् सृज्यते इत्यतः
सः एव कारणशरीरः इति कथ्यते। कः? ईश्वरः इत्युक्तौ अज्ञानम् इत्यर्थः। अल्टिमेट्लि इट् इस् अज्ञान ओन्लि, बट् ब्रह्माण्डस्य सुषुप्तिस्थानीयः ईश्वरः अथवा हिरण्यगर्भः एव कारणशरीर अभिमानी देवता, सः एव जगतः सर्जनं करोति, सृष्टिं करोति इत्यर्थः। आनन्दप्रचुरः इत्यतः आनन्दमय कोशः, कोशवत् आच्छादकत्वात् इत्यर्थः। सः तत्र प्राज्ञस्य स्थितिः इत्युक्तौ सुषुप्तावस्थायां कीदृशं ज्ञानं भवति? सुखम् इति ज्ञानं भवति। कथं? न किञ्चित् अवेदिशम् इति ज्ञानं खलु। अतः आनन्दः एव तादृश आनन्दप्रचुरत्वं, प्रचुरः इत्युक्तौ अधिकतया आनन्दः इत्यर्थः। अधिकम् आनन्दं भवति इत्यतः आनन्दमयकोशः इत्यपि कथ्यते। कारणशरीरम् आनन्दमयकोशः द्वयमपि तथैव, द्वयमपि सेम् इत्यर्थः, तुल्यमस्ति उभयत्र। सर्वेषाम् उपरमः अत्र भवति इत्यतः सुषुप्तिः, सर्वेषां जीवानाम् उपरतिः तत्रैव भवति इत्यतः सुषुप्तिः इत्यपि कथ्यते। अतः इदानीं सुषुप्ति इति अवस्था, आनन्दमयकोशः, कारणशरीरम् इति त्रयाणाम् एकत्रीकरणं। ज्ञातं वा? किमर्थं वदन्नस्मि? कारणशरीरम् अनन्तरं स्थूलशरीरम् इत्यादिकम् आगच्छति अग्रे। तर्हि तत्र शरीरस्य, कोशस्य, तत्र विद्यमान अवस्थायाः, तत्र विद्यमान देवतायाः कः सम्बन्धः इति प्रश्ने सति इदं ज्ञातव्यं भवति। सुषुप्तिः इति अवस्था, आनन्दमयः इति कोशः, कारणशरीरम् इति शरीरम् इत्यर्थः। तत्र अत्र दर्शितमस्ति स्थूलशरीरं किम् इदम् अस्माभिः दृश्यते, तादृशं सर्वमपि स्थूलशरीरं बहिः दृश्यते इत्यर्थः। अवस्था का? जाग्रत् इति अवस्था। तत्र कः कोशः? अन्नमयः कोशः, अन्नमयः एव कोशः। तर्हि स्वप्नस्थानम् इति, स्वप्नम् इति अवस्था, यथा जाग्रत् इति अवस्था, इदानीं स्वप्न इति अवस्था, स्वप्नमिति। स्वप्नस्थाने तु कोशत्रयं भवति। प्राणमयः, किमनन्तरं वदन्तु? मनोमयः, विज्ञानमय, विज्ञानमयपर्यन्तं प्राणमय मनोमय, प्राणमय मनोमय विज्ञानम् इत्येवं आनन्दमयः नास्ति, कोशत्रयं प्राणमयः, मनोमयः, विज्ञानमयः इत्येतत्त्रयं सूक्ष्मशरीरम् इति कथ्यते। किमिति? सूक्ष्मशरीरम् इति। तत्र किं? स्वप्नावस्था सूक्ष्मशरीरम् इत्यर्थः। कोशत्रयमपि किं? प्राणमयः, मनोमयः, विज्ञानमयः। तर्हि अन्तिमं किं? सुषुप्तिस्थानी। सुषुप्तिः इति अवस्था, तत्र कोशः कः? आनन्दमयः कोशः। शरीरं किं? कारणशरीरम् इत्यर्थः। अतः एतत् स्मरन्तु सम्यक्। जाग्रत्, स्वप्न, सुषुप्ति, स्थूल, सूक्ष्म, कारण, अन्नमय, प्राणमय, मनोमय, विज्ञानमय, आनन्दमयः इत्येवं कोशाः, अवस्थाः, पुनश्च शरीराणि इत्यर्थः। अत्र अस्मिन् पार्श्वे दृश्यते, यदि शक्यते पश्यन्तु। तत्र सूक्ष्मशरीरे किं किं भवति इति प्रश्नः। सूक्ष्मशरीरे 17 विभागाः भवन्ति। के ते विभागाः? 5 ज्ञानेन्द्रियाणि, 5 कर्मेन्द्रियाणि, 5 वायवः, पुनश्च मनः, बुद्धिः इत्येवं 17 इन्द्रियाणि इति न कथ्यन्ते, एवं 17 अवयवाः, 17 अवयवाः एव सूक्ष्मशरीरे भवति इत्यर्थः। ज्ञातम्? एतद्विषये अग्रे ज्ञायते एव। सृष्टिकाले एतस्य कथं तर्हि इन्द्रियस्य उत्पत्तिः कथं जातम्, इन्द्रियस्य सृष्टिः कथं जातं, केन गुणेन? सत्त्वगुणेन इन्द्रियं, ज्ञानेन्द्रियं वा, रजोगुणेन ज्ञानेन्द्रियं वा, तर्हि मनसः सृष्टिः कथं जातम् इत्यादिकं सर्वं सृष्टिक्रमे ज्ञायते। इदानीं कोशस्य विषये आगतमिति, प्रसङ्गात् आगतमिति कृत्वा तदपि उक्तवान् तावदेव। अग्रे व्यष्टि अज्ञानः, इदानीं समष्टि अज्ञानस्य विचारे निरूपितमस्ति। इदानीम् उक्तं समष्टिः इत्युक्तौ कथम् इति। इदमेव समष्टि अज्ञानम् ईश्वर अथवा हिरण्यगर्भः इति कथयन्तु चिन्ता नास्ति। यतोहि हिरण्यगर्भे एव सर्वेषां जीवानां लयः इत्युक्तौ यथा अहं सुषुप्तौ गच्छामि तद्, यथा अन्ये सुषुप्तौ गच्छन्ति तद्वत् इदं जगत् प्रलयकाले हिरण्यगर्भे गच्छन्ति सुषुप्तौ इत्यतः हिरण्यगर्भः समष्टि अज्ञानस्य सुषुप्तिस्थानीयः देवता, अथवा हिरण्यगर्भस्य एव अपरं नाम अस्ति ईश्वरः इति, तावदेव। ज्ञातम्? इदानीं व्यष्टि अज्ञानस्य विचारे, तस्य एव वनस्य व्यष्टि अभिप्रायेण वृक्षः इति व्यपदेशः। तदेव पूर्वम् उक्तं। यदि वनम् अस्ति, वने
एकः एव वृक्षः। इदानीं सर्वे किं कर्तिताः सन्ति, अतः एकः एव वृक्षः अवशिष्टः अस्ति। तद्वत् व्यष्टि अभिप्रायेण वृक्षः इति व्यपदेशः। तथा अज्ञानस्य व्यष्टि अभिप्रायेण अनेकम्, अनेकम् इत्यस्य अर्थः मेनी, नाट् लैक् देट्, ऐ मीन् विच् मीन्स् भिन्नः इत्यर्थः। separately vypadeshah, separately I will call every single jiva, individually I will call them in that way. Anekam, that doesn't mean many, I mean, as I said, all together samashti, separately vyashti, right? So you should not get confusion by that word anekam. Anekam ityasya arthah bhinnam bhinnam ityarthah. Ajnanasya vishayakam idam व्यस्तम इत्यस्य व्यष्टिः तथा समस्तम इत्यस्य समष्टिः इति। यत्तु भिन्नं भिन्नं भवति, व्यस्तम व्यस्तम इत्यस्य व्यष्टिः, समस्तम सर्वे मिलित्वा इत्यस्य समष्टिः। यथा समष्टिः उत्कृष्टस्य ब्रह्मणः उपाधिः, अतः विशुद्धसत्व प्रधान। पूर्वमुक्तं समष्टि अज्ञानं तु विशुद्धसत्वस्य ब्रह्मणः उपाधिः इत्यतः विशुद्धसत्व प्रधान इति उच्यते। समष्टिः इत्युक्तौ विशुद्धम् इत्युक्तौ विशेषेण शुद्धं, कंप्लीटली प्यूर् इत्यर्थः। तस्य आवरणत्वेन तिष्ठति इत्यतः विशुद्धसत्व प्रधान। तथा व्यष्टिः इत्युक्तौ भिन्नं यदा भवति तदानीं निकृष्टस्य जीवस्य उपाधिः, अतः मलिनसत्वं। ब्रह्मणः परमात्मनः शुद्धसत्वं, विशुद्धं सत्वं तस्य। अस्माकं जीवानाम् इत्युक्तौ वयं तु अनेकम् इति चिन्तयामः खलु भिन्नरूपेण, अतः अस्माकं तु मलिनं सत्वं न्यूनं, रजस्तमादिकम् अधिकम् इत्यस्मिन् अर्थे स्वीकुर्वन्तु, चिन्ता नास्ति। मलिनसत्वस्य प्रधानः भवति इत्यस्य अर्थः। अतः सः सर्वज्ञः सर्वान्तर्यामी इत्यादि पदेन कथ्यते इत्यर्थः। Give me my phone, no, sir. Because again, if power goes, I can see that. हाँ, शुद्ध इस् शुद्धं, विशुद्धम् इत्युक्तौ विशेषेण शुद्धं। पुनः तत्र सम्यक् कर्तुं किमपि नास्ति इत्यर्थः, तावत् शुद्धम् इत्यर्थः। तत्र पूर्वं मया उक्तमासीत्। तर्हि निकृष्टम्, उत्कृष्टं, मलिनसत्वं, विशुद्धसत्वम् इत्यादिकम् अस्ति खलु। तर्हि एकः अस्ति तत्र एकः अस्ति, श्रियः पतिः निखिल हेय प्रत्यनीक कल्याणैकतानः स्वेतर समस्त वस्तु विलक्षणानंत ज्ञानानंदैक स्वरूपः स्वाभाविकानवर अनवधिक अतिशय ज्ञान बल ऐश्वर्य वीर्य शक्ति तेज प्रवृत्ति असंख्येय कल्याण गुणगणान्वितः। किमर्थं सः विशुद्ध सत्व इत्युक्तौ वयं सर्वान्तर्यामी इत्यादि विशेष गुणं तत्र व्यपदेशं कुर्मः वयं तस्य उपरि। तद्वदेव स्वाभिमत अनुरूप ऐकरूपाचिन्त्य दिव्याद्भुत नित्य निरवध्य निरतिशय औज्ज्वल्य सौन्दर्य सौकुमार्य लावण्य यौवनाद्य अनंत गुणगणनिधिः इति रामानुजाचार्याः तेषां भाष्ये कथयन्ति विष्णोः विचारे। सः विष्णु इत्युक्तौ कः इत्यस्य अयमर्थः, सः परमात्मा एव। अस्माभिः अद्वैतिभिः किं कथ्यते इत्युक्तौ परमात्मा इति। तत्र विष्णुः वा ईश्वरः वा किमपि न वदामः अद्वैतिनः, परन्तु रामानुजाचार्याः विशिष्टाद्वैते तु विशिष्टं तत्र योजयिमर्थम् इत्युक्तौ इदानीं पश्यन्तु, अद्वैतम् इत्युक्तौ प्रायेण सर्वेषामपि कन्फ्यूषन् एव भवति। किमर्थं सामान्यं भवति खलु, एकवारं जीवः इति वदामः, अनन्तरं सः परमात्मा इति वदामः। दक्षिणामूर्तिस्तोत्रे तु आरम्भे परमात्मा इति उक्त्वा सः भवतः अन्तः यः अस्ति सः एव इत्यर्थः भवति। तर्हि कथम् अवगन्तव्यम् इति सामान्यजनानां तु किं भवति, बहु कठिनं भवति। तस्य निवारणार्थं ते सर्वमपि विशिष्टगुणं तत्र परमात्मनि आरोपितवन्तः। किम् इदानीम् एवं चिन्तयन्तु, अत्र एकः बालः अस्ति, अत्र एकः अस्ति। एकस्य उपरि भवन्तः बहु समीचीनं किमपि पैंट शर्ट बेल्ट कोट इत्यादिकं संस्थापयन्ति, हैट चश्मा सर्वमपि ओके। अन्यस्य तु किमपि मलिनं वस्त्रं किमपि स्मॉल शॉर्ट इत्यादिकं स्थापयन्ति। यत् कः स्थापितवान्? अहं स्थापितवान्। किमर्थम्? एषः शुद्धः एषः मलिनः इति व्यपदेशः। तद्वदेव परमात्मा इत्युक्तौ ते किं कृतवन्तः, सः निरतिशयः किम् आनन्दस्वरूपः
सौन्दर्यं सौकुमार्यं लावण्यम् औज्ज्वल्यम् इत्येवं सर्वमपि उत्कृष्टम् उत्कृष्टम् एवं परमात्मनि तदेव सर्वमपि निकृष्टं निकृष्टम् इति जीवे तद्वदेव पश्यन्तु अल्पज्ञत्वम् अनीश्वरित्वम् अहं न जानामि इत्यादि चिन्तनम् एतत् सर्वं जीवे एवं द्विधा दर्शितवन्तः केवलं किमर्थम् ओन्ली फॉर अंडरस्टैंडिंग पर्पस इति वदामः खलु तथा अतः एव विशिष्टेन परमात्मानं निरूप्य specially they have explained Ramanuja Acharya has explained Paramatman in a special way and finally he says the same thing that there you will get Advaita. That's the reason that is Vishishta Advaita Vishishtam Advaitam Vishishta Rupena Nirupayati इत्यर्थः ज्ञातं तथा अतः पश्यन्तु अतः सः आत्मा सर्वज्ञः किं तत् सर्वज्ञ सर्वशक्ति गुणात्मकः सत्यम् अतः एव सः सर्वज्ञः सर्वशक्ति गुणात्मकः इति वदामः परन्तु जीवं कथं जीवस्य व्यपदेशः कथम् अल्पज्ञत्वम् अल्पज्ञः अहं सर्वज्ञः वा नास्मि अहम् अल्पज्ञः तद्वदेव अहमेव ईश्वरः नास्मि अहम् ईशा न अहं कस्यचन राज्यस्य अधिकारी न अतः अहं किम् अनीश्वरः इत्येवं सर्वमपि किं वदामः उत्कृष्टं नास्ति मयि सर्वमपि निकृष्टमेव इत्यर्थः ज्ञातं वा अतः जीवे पुनश्च ईश्वरे एतद् उभयमपि दर्शयितुं ते किं वदन्ति सर्वज्ञत्वं तत्र अल्पज्ञत्वम् अत्र इति व्यपदेशं कुर्वन्ति इत्यर्थः तत्र किम् अस्ति तदेव माण्डुक्य उपनिषदि पुनः अस्ति प्रज्ञानघनः आनन्दमयः आनन्दभुक् चेतोमुखः एव प्राज्ञः इति कुत्र सः प्राज्ञः जीवे तद्वदेव भवन्तः समग्रस्य विश्वस्य चिन्तयन्ति चेत् प्रज्ञानघनः आनन्दमयः इत्युक्तौ हिरण्यगर्भः इति पुनः एकं वदामि पुनः अहं तद् ईशावास्यस्य एव वदामि किम् इत्युक्तौ सर्वे अपि जीवाः अस्मिन् जगति कर्मादिकं कृत्वा किम् अन्तिमं स्थानं पितृलोक देवलोक सर्वमपि अतिरिच्य अन्तिमं स्थानं गन्तव्यम् आत्मभिन्नम् अन्तिमं स्थानम् इत्युक्तौ हिरण्यगर्भस्थानम् इति उक्तम् हिरण्यगर्भस्थानं गत्वा किं कुर्वन्ति इति प्रश्नः हिरण्यगर्भस्थानं गत्वा तत्रैव वसन्ति इत्येव वदन्ति ते हिरण्यगर्भस्थानमेव अन्तिमं लक्ष्यं न किमर्थं हिरण्यगर्भः इत्युक्तौ सगुणब्रह्म गुणसहितः सः यथा तत्र सर्वज्ञत्वादि गुणमस्ति खलु तत् सर्वमपि हिरण्यगर्भस्य एव न तु आत्मनः आत्मा तु किं निर्विकल्पः केवल ज्ञानस्वरूपः तावदेव तत्र किमपि नास्ति यदि भवन्तः एकं गुणम् आरोपयन्ति सः हिरण्यगर्भः इति व्यपदिश्यते अतः तत्रैव गत्वा तत्रैव भवामः वयं हिरण्यगर्भस्यापि सुषुप्तिः इत्युक्तौ यदा समष्टि अज्ञानं निवार्यते इत्यर्थः सत्यं खलु यदा अहम् इदानीम् उपविशामि मम तु जाग्रदवस्थायाः सर्वमपि चिन्तनम् अस्ति मम मनसि स्वप्ने भवामि जाग्रदवस्था भवति वा निवारितं भवति परन्तु किं भवति स्वप्नं भवति जाग्रदवस्था अपि नास्ति स्वप्नमपि नास्ति सुषुप्तौ किमपि नास्ति केवलं सुखमेव भवति तद्वत् सर्वस्यापि तथैव अनुभूतिः अस्ति खलु तद्वत् यदा हिरण्यगर्भः अपि सुषुप्तिस्थानं गच्छति इत्यस्य प्रलयं गच्छति इत्यर्थः तदानीं सुषुप्तिं हिरण्यगर्भः गच्छति इत्यस्य अर्थः ब्रह्मणा सह भवति इत्युक्तौ तत् विशुद्धसत्त्वप्रधानाया माया विद्यते सा निवार्यते सः प्रकाशते इत्यर्थः केवलं ज्ञातं वा इदानीं स्फटिकमस्ति अत्र पुष्पमस्ति अहं स्फटिकं निवारयामि चेत् अज्ञानं गच्छति वा पुष्पं निवारयामि चेत् गच्छति वा यदा पुष्पं निवारयामि स्फटिकं प्रकाशते तद्वदेव यदा मलिनं निवार्यते जले मालिन्यम् अस्ति इदानीं जलपानं करणीयमस्ति अहं वने कुत्रचित् नष्टः अहं ऐ हेव् लास्ट् सम्वेर् ओके देयर इस् अ लेक् सरोवरः सरः अस्ति तत्र गच्छामि किञ्चित् मालिन्यमिति भाति किमर्थम् इत्युक्ते अहम् अत्र बिस्लेरी वाटर् पीतवान् आसम् अतः तत्र मालिन्यमिति दृश्यते तत्र गत्वा अहं किञ्चित् एवं सर्वम् आवारकं तत्र विद्यमानतृणादिकम् अपसार्य एवं शुद्धं स्वीकृत्य पिबामि तद्वदेव यदा अज्ञानं निवार्यते तदानीं चैतन्यं प्रकाशते इत्यर्थः यदा मालिन्यम् आगच्छति अज्ञानं तदानीं तं वयं हिरण्यगर्भः इति कथयामः तावदेव विचारः ज्ञातं वा अग्रे अतः प्राज्ञः सुषुप्तौ
अतिसूक्ष्माभिः अज्ञानवृत्तिभिः आनन्दम् अनुभवति येन च सुखम् अहम् अस्वाप्स्वम्। पश्यन्तु, तद्दिने मया उक्तमासीत्। अतः प्राज्ञः इत्युक्तौ सर्वेपि वयं प्राज्ञाः एव सर्वेपि वयं किं कुर्मः, सुषुप्तौ अतिसूक्ष्माभिः अज्ञान वयं प्रथमम् एवं चिन्तयामः, वयम् आनन्दम् अनुभवामः, अथवा प्राज्ञः अथवा जीवः आनन्दम् अनुभवति सुषुप्तिस्थाने, सुषुप्तिकाले आनन्दम् अनुभवति। आनन्दः एव सः। अरे आनन्दम् अनुभवति इत्यस्य ओ तर्हि सः आत्मना सह भवति वा, सः एव ब्रह्म भवति वा? न भवति। किमर्थम्? अतिसूक्ष्माभिः अज्ञानवृत्तिभिः सह सः आनन्दम् अनुभवति चेदपि तत्र अतिसूक्ष्मरूपेण अज्ञानस्य आवरकं भवत्येव इत्यर्थः। इदानीं भवन्तः कुत्रचित् विशिष्टम् एकं पेण्टिङ्ग् अस्ति, बहु अद्भुतमस्ति, तस्य पुरतः एकं पर्दा स्थापयन्ति खलु, जानन्ति एतत् एवं किं वदामः तस्य कृते, नै संस्कृतभाषायाम् एकं पदम् अस्ति, जवनिका इति, जवनिका इति। इदानीम् उत्तमम् उदाहरणम् अस्ति। विवाहकाले अत्र वरः अस्ति, अत्र वधूः अस्ति, मध्ये एकं स्थापयन्ति खलु, उभावपि किञ्चित् यत्किञ्चित् पश्यन्ति, परन्तु समीचीनतया द्रष्टुं न शक्नुवन्ति। तदानीम् एवम् अपसार्य दर्शयन्ति, सत्यं वा, अयमस्ति वरः, इयमस्ति वधू इति। तद्वदेव अतिसूक्ष्माभिः अज्ञानवृत्तिभिः माया बद्धा एव भवति सुषुप्तिकालेपि। अतः वयम् आत्मना सह न भवेम, परन्तु आत्मनः पार्श्वे इत्युक्तौ आत्मनस्य निकटे भवेम इत्यतः सुखस्य अनुभवः भवति इत्यर्थः। ज्ञातम्? सुषुप्तौ अपि आत्मानुभवः याथार्थेन न भवति, गुणत्रययुक्तमेव अज्ञानं तत्र आवृत्तमेव एवकारं द्विधा आगतम्, एकं निवार्यते। अस्तु, अतः एव कैवल्योपनिषत् वदति। एवञ्च कैवल्योपनिषत् एवं वदति, किं वदति? सुषुप्तिकाले सकले विलीने तमोविभूतः सुखरूपमेति इत्यर्थः। तद्दिने रामूर्ति सर् एकं प्रश्नं पृष्टवन्तः आसन्, उक्तवन्तः आसन्, किमित्युक्तौ सुषुप्तिस्थाने यत् ज्ञानम् अस्माभिः अनुभूयते तत् समीचीनं ज्ञानं न, यतोहि वयं स्वप्नकाले तत्र गच्छामः इति। अतः तत्र तमोविभूतः सुखं तत्तु यत् अनुभूयते सुषुप्तिकाले सकले विलीने इत्युक्तौ अन्याः अवस्थाः यदा विलीनम् अन्तः गच्छन्ति तदानीं सुषुप्तिकाले एकं सुखम् इति अनुभूयते खलु, सः तत् सुखं तमाविभूतः इत्यर्थः। तमसा आवृतमेव, याथार्थज्ञानं न इत्येव अर्थः इति। सुषुप्तौ तमसा आवृतः जीवः सुखरूपम् अनुभवति इत्यर्थः। तदेव सुखरूपम् इत्यस्य सुखमेव न सुखरूपम् इति, अस्य अयम् अर्थः। तदेव तद्दिने उक्तवान् आसं प्रायेण। एकः पृच्छति, भवान् गवयं दृष्टवान् वा इति। गवयः इत्युक्तौ कः अर्थः? तत् किमुच्यते? कोडैकेनाल् मध्ये ते अटन्ति खलु प्राणिनः, गवयः कोडैकेनाल् मध्ये महिषवत् भवन्ति, बफेलोवत् भवन्ति, आङ्ग्लभाषायां बैसन् तत् तस्य कृते गवयः इति वदन्ति। अहं गवयं न दृष्टवान्, अथवा अहं गवयं दृष्टवान् अस्मि, कोडैकेनाल् अहं गतवान् दृष्टवान्, अन्यः कश्चन न गतवान्। सः पृच्छति, गवयः कथं भवति, मम कृते वदतु। अहं वदामि, कर्णद्वयं भवति, पादचतुष्टयं भवति, लाङ्गूलं बहु, पुच्छं बहु एतद् भवति, शरीरं बहु बृहद् भवति इत्यादिकं वदामि। तदानीं सः पृच्छति, ओहो तर्हि अहं गोशालायां गां दृष्टवान्, तद्वदेव भवति वा इति। अहं वदामि, किमपि सादृश्यज्ञानं भवेत् खलु, अतः वदामि, सत्यं, यथा गोशालायां दृष्टवान्, तत्तु गौः अस्ति, महिषः अस्ति खलु, महिषः इत्युक्तौ बफेलो, किञ्चित् बल्की भवति, अतः महिषं दृष्टं, तद्वदेव भवति। महिषस्य अपेक्षया किञ्चित् उन्नतः एव भवति, परन्तु महिषवत् भवति। इतः परं यदि भवान् अरण्यं गच्छति, यदि महिषवत् एकं प्राणिनं पश्यन्ति चेत् गवयः इति चिन्तयतु इति। तर्हि अरण्यं गत्वा गवयस्य ज्ञानप्राप्तिपर्यन्तं तस्य गवयज्ञानं नास्ति, गवयरूपज्ञानम् अस्ति तावदेव। ज्ञातं खलु? तद्वदेव सुखस्य अनुभवः न, सुखरूपस्य अनुभवः सुषुप्तौ इत्यर्थः। एवं याथार्थेन नैजं सुखम् इत्युक्तौ आनन्दवाप्तिः इत्येव अर्थः अनेन बुध्यते। ज्ञातं? यथा अस्वाप्स्वं कुत्र इति न ज्ञायते। सेकेंड लाइन, सुषुप्तौ अपि आत्मानुभवः।
सुखम अहम अस्वाप्स्वम, हाँ सत्यम, अहम अस्वाप्स्वम, पास्ट टेंस, अस्वाप्स्वम, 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 स्पेलिंग मिस्टेक, अस्वाप्स्वम, सुप्तः, स्वपिमि, अस्वाप्स्वम, पास्ट टेंस, तदेव भवति अभवत् इति रूपेण अस्वाप्स्वम। Sukha Rupa, not its ultimate Sukha is not that one. That is also Sukha Rupa. Which means kind of Sukha, but it is not exact the same way. If I say I don't know phone, it's like this, yeah, something he will show me remote, but remote is not phone, no. Some numbers, digits are there. Here also digits are there, but both of them are not same. So I'll just, okay, like this it will be. Then I'll go to some shop. It's like that only. Then this must be a phone, I'll think. But until going to a shop and finding a phone similarity, after seeing the similarity, then I'll understand this is phone. Till there, I have a knowledge about phone, but directly I was not having that knowledge. The same way, until reaching Brahman, I am having an experience of Sukha, but not the real one. After getting jnana, what kind of Sukha I'll get? Not same this one. Slight difference is there, which means ajnana is still there in Sushupti sthana, in Sushupti kala also. अभेदः वृक्षवत् किं तत् मध्ये अभेदः तथा वृष्टिसमष्ट्योः मध्ये अपि व्यष्टिसमष्ट्योः मध्ये अपि अभेदः तदेव अर्थः। वृक्षः अस्ति, वनम् अस्ति, उभयोः मध्ये अभेदः एव खलु, भेदः अस्ति वा? यदि एकं स्वीकृत्य वदामि अयं वटवृक्षः, कुत्रचित् दण्डकारण्यं गतवान्, अयं वटवृक्षः, अयम् अश्वत्थवृक्षः, अयं किमपि अन्यद्वृक्षः इति वदामि, तावदेव। परन्तु वने पुनश्च वृक्षे भेदः नास्ति, अभेदः एव। तद्वदेव व्यष्टिसमष्ट्यो अहं भिन्नः सः भिन्नः, परन्तु अहं भिन्नः सः भिन्नः सर्वेपि ब्रह्माण्डे एव सन्ति। अतः विभागं कृत्वा वदामि चेत् भिन्नाः, मिलित्वा वदामि चेत् अभिन्नाः इत्यर्थः, तावदेव। अग्रे यथा ईश्वरस्य कारणशरीरम् उक्तं तथा प्राज्ञस्यापि परन्तु व्यष्टिरूपेण इत्यर्थः। इदानीं पूर्वम् उक्तमेव, ईश्वरस्य कारणशरीरम् उक्तं, समष्टि एतत् समये ईश्वरस्य इदं कारणशरीरम् इति उक्तं खलु, तद्वदेव व्यष्टि इत्युक्तौ भवतां ज्ञानमस्ति तद्विषये। इदानीम् इदम् अन्नमयशरीरम् इत्युक्तौ जागृतावस्था, तद्वदेव प्राणमय मनोमय विज्ञानमयं तु स्वप्नस्थानीयं, तत्र भिन्नः कश्चन। तद्वदेव सुषुप्तिस्थाने भिन्नः, अयम् अत्र भिन्नरूपेण व्यष्टिरूपेण प्राज्ञः, मयि विद्यमानः प्राज्ञः, समस्तरूपेण विद्यमानः ईश्वरः इत्यर्थः, तावदेव। एवम् अज्ञानोपहितयोः ईश्वरप्राज्ञयोः अभेदः, अतः एव ईश्वरः प्राज्ञः, उभयोः मध्ये भेदः नास्ति, अभेदः एव, उभावपि एकमेव इत्यर्थः। उभयोः ईश्वरप्राज्ञयोः मध्ये भेदः नास्ति, अभेदः एव सर्वात्मनः। कथम् इति प्रश्नः। यथा वृक्षावच्छिन्नः वनावच्छिन्नः च आकाशः एकः एव, तथा ईश्वरप्राज्ञयोः अपि। इदानीं चिन्तयामः, अत्र एकः वृक्षः अस्ति, अत्र एकं वनम् अस्ति, वनस्य परितः आकाशः अस्ति वा? अस्ति। वृक्षस्य परितः आकाशः अस्ति वा? अस्ति। तर्हि वृक्षम् आच्छाद्य आकाशः तिष्ठति, अत्र वनम् आच्छाद्य आकाशः तिष्ठति, तेन कारणेन आकाशः भिन्नः इति भवति वा? न भवति। आकाशस्तु सः एव आकाशः, परन्तु अत्र एकमेव वृक्षम् आवृत्य तिष्ठति, अत्र समग्रं सहस्राधिकवृक्षान् आवृत्य तिष्ठति। तद्वदेव किम् ईश्वरप्राज्ञयोः अपि सर्वदा अयं भेदः उपाधिना जायते इत्यर्थः। आकाशः एकम्, उपाधिः कः? वृक्षः। वृक्षः उपाधिः इत्यतः वृक्षावच्छिन्नः आकाशः, अत्र वनमेव उपाधिः इत्यतः वनावच्छिन्नः आकाशः। तद्वत् व्यष्टि अवच्छिन्नम् इत्यतः, व्यष्टि अज्ञान अवच्छिन्नम् इत्यतः प्राज्ञः, समष्टि अज्ञानम् अवच्छिन्नम् इत्यतः ईश्वरः इति व्यपदेशः। परन्तु चैतन्यं तु एकमेव इति आकाशवत्। सत्यम्, यथा एकस्मिन् शरीरे बहूनि अङ्गानि सन्ति, एवं भेदः सर्वदा उपाधिना जायते। उपाधिं विना यदि पश्यामः तर्हि ईश्वरप्राज्ञयोः चैतन्यांशेन अभेदः एव। तदेव वयं किं चिन्तयामः इत्युक्तौ उपाधिना चिन्तयामः, तदेव। पुनः घटः मठः, मठः इत्युक्तौ प्रकोष्ठमिति स्वीकुर्वन्तु। अत्र एकः घटः अस्ति, अत्र मठः अस्ति, प्रकोष्ठमस्ति।
घटं संस्थापितवान्, घटस्य अन्तः आकाशः अस्ति, मठस्य अन्तः अपि आकाशः अस्ति। घटस्य अन्तः विद्यमानः आकाशः पुनश्च मठस्य अन्तः विद्यमान आकाशः भिन्नः भिन्नः भेदः एव। कियत्पर्यन्तं? घटस्य घटमठयोः, घटः इति उपाधिः, मठः इति उपाधिः, उपादेः नाशपर्यन्तं। घटं नाशयन्तु, तदानीं कुत्र अस्ति घटः अवच्छिन्नम् आकाशं? नास्ति, एकमेव तत्। तद्वत् भवन्तः प्राज्ञं नाशयन्तु अथवा ईश्वरं नाशयन्तु इत्युक्तौ निवारयन्तु इत्यर्थः। तत् अज्ञानं निवारयन्तु, तदानीं किम् अवशिष्यते? चैतन्यमेव अवशिष्यते इत्यर्थः। एवम् अग्रे एतदेव पश्यन्तु, तत्र आधारभूतः अज्ञानादिरहितः शुद्धः अनिर्वचनीयः आत्मा अथवा चैतन्यं तत्र अस्ति अस्मिन् पार्श्वे। अत्र आधारभूतः वनवृक्षाद्युपाधिरहितः आकाशः एकः एव। आवरक पश्यन्तु, वृक्षः एकः अस्ति, वनं बहवः वृक्षाः सन्ति, आकाशः द्वयमपि आवृत्य तिष्ठति। वृक्षः यदि नास्ति, उपाधिः वृक्षः, तत्रापि वनं यदि नास्ति तर्हि किम्? आकाशस्तु आकाशः एव। तद्वदेव अत्र अयं तु बिम्बप्रतिबिम्बवादः इति उच्यते, वेदान्ते बहुधा उपयुज्यते। अस्मिन् पार्श्वे विद्यमानः बिम्बप्रतिबिम्बवादः इति। पश्यन्तु, तत्र जलाशयः अस्ति, जलाशये पौर्णिमायां चन्द्रः दृश्यते। अत्र पौर्णिमायामेव स्वीकुर्वन्तु, एकस्मिन् चषके जलं स्थापयन्तु, चन्द्रः अस्ति वा? अस्ति। अस्तु, इदानीम् एवं कुर्वन्तु, अत्र एकः चषकः, ग्रीन् कलर् चषकः, हरिद्वर्णीयः, तत्र चन्द्रः अस्ति, जलम् अस्ति इत्यर्थः अन्तः, तत्र चन्द्रः अस्ति। अत्र रक्तवर्णीयः चषकः, तत्रापि चन्द्रः अस्ति। अत्र कुत्रचित् घटे अस्ति जलं, तत्रापि चन्द्रः। अत्र बृहत् पात्रे अस्ति, तत्रापि चन्द्रः। एवं 10 पात्राणि स्थापितवन्तः भवन्तः। तत्र सर्वत्रापि चन्द्राः एव भासन्ते। कति चन्द्राः तर्हि? 10 चन्द्राः। याथार्थेन कति चन्द्राः अस्ति? एकः एव। अतः यदा अत्र विद्यमानानि पात्राणि नाश्यन्ते, अथवा उपाधिः इत्यर्थः पात्रमित्यस्य, तस्य निवारणं भवति, तदानीं चन्द्रः कुत्र गतः? सः प्रतिबिम्बितः आसीत्, याथार्थेन एकः एव चन्द्रः इति उपरि पश्यामः। तद्वदेव किम् अत्रापि ईश्वरप्राज्ञयोः अपि प्राज्ञः अत्र अस्ति एकः। तत्र ईश्वरः इत्यत्र दर्शितं ब्रह्माण्डम् इत्यस्य अर्थः। भवन्तः तत् जूम् कृत्वा पश्यन्तु, अनन्तरम्, इदानीं मास्तु। तत्र सप्तलोकः, उपरितनः अधस्तनलोकः इत्यादिकं दर्शितमस्ति, किमपि समग्रमपि मिलित्वा एकमेव ब्रह्माण्डम् इत्यर्थः। तत्र ब्रह्माण्डस्य सुषुप्तेः देवता अस्ति ईश्वरः। व्यष्टेः इत्युक्तौ एकस्य प्रत्येकस्य जीवस्य, प्रत्येकं जीवस्य अस्ति सुषुप्ति अधिदेवता अस्ति प्राज्ञः इति। यदा आवारकम् अज्ञानं गच्छति तदानीं प्राज्ञः अपि नास्ति, ईश्वरः अपि नास्ति, अवशिष्टं शुद्धं चैतन्यं केवलम् इत्यर्थः। अग्रे एतदेव अन्तिमं चैतन्यं तुरीयम् इति उच्यते। इदानीम् आगतं तुरीयम् इति। एतावत्पर्यन्तं सर्वमपि उक्त्वा इदानीं तुरीयं। तदेव तुरीयम् इत्युक्तौ स नान्तः प्रज्ञं न बहिष्प्रज्ञं नोभयतः प्रज्ञं न प्रज्ञं न प्रज्ञानघनम् इत्यादिकम् उक्तं खलु माण्डुक्ये। तदेव तत्र सः एव तुरीयः इति कथ्यते, तुरीयम् इति। यत्तु सुषुप्त्यपि सुषुप्तस्थानस्यापि अधिकतया विद्यते, तत् सूक्ष्माभिः, सूक्ष्म अज्ञानवृत्तिभिः इति पूर्वम् उक्तं खलु। तत् आवरणमपि नश्यते। यथा जवनिका निवार्यते, वरस्य मुखं वधू पश्यति, समीचीनतया दृश्यते, तद्वदेव सूक्ष्ममपि अज्ञानं निवार्यते, तदानीं सुखमेव, इदानीं सुखरूपं नास्ति, सुखमेव इत्यर्थः। तदेव उक्तं खलु तत्र। पश्य, तद्विषये वदामि पुनः। तुरीयम् इति तद्विषये भवन्तः जानन्ति। तदेव आवारकं यदि गच्छति इत्युक्तौ प्राज्ञः अपि नास्ति, ईश्वरः अपि नास्ति, अवशिष्टं शुद्धं चैतन्यं, तदेव तुरीयम् इत्यर्थः। तावदेव। तत्र एकः विषयः अवगन्तव्यः अस्ति। तत्र बाक्स् मध्ये अस्ति, वाच्यार्थम् उपाधिसहितं चैतन्यं तथा लक्ष्यार्थम् उपाधिरहितं चैतन्यं दर्शयति इति वदामि। इदानीम् एकं वाक्यम् अस्ति, गाम् आनय। कः अर्थः? You go outside. What is the meaning? You need to go outside. That's the meaning directly. That's all. Gam anaya ityasya ayam artha. Go and get that cow. That's all the meaning. Vacyartha ityukto padena avagatah arthaha vacyarthaha samanyatah vacyarthaha. Kalingah sahasikah iti dvitiyam asti. Kalingah sahasikah iti. Lakshyaarthaha iti uchyate. Kah arthaha?
कलिङ्गः इति किम् एकः प्रदेशः, कलिङ्गदेशः, पूर्वस्मिन् समये कलिङ्गदेशः इति कलिङ्गः। तर्हि कलिङ्गदेशः एव ब्रेव् इति सः अर्थो वा? नास्ति। कलिङ्गदेशे कश्चन वीरः वर्तते, सः साहसी अस्ति इति वक्तुं कलिङ्गः साहसिकः इति उच्यते। तत्र कलिङ्गदेशः एव साहसी इत्यर्थो न, परन्तु तत्र लक्ष्यार्थेन अन्तः विद्यमान डीप् मीनिङ्ग् इत्यर्थः, तथा स्वीक्रियते लक्ष्यार्थः इति। अन्यत् किञ्चिदस्ति व्यङ्ग्यार्थः इति। व्यङ्ग्यार्थः इत्युक्तौ कन्नडभाषायां व्यङ्ग्यः इत्यर्थः नास्ति। किमर्थम् इत्युक्तौ सशङ्खचक्रो हरिः इति अस्ति। यः शङ्ख चक्र गदा पद्म इत्यादिकं धृत्वा तिष्ठति सः हरिः इति। यदि अहं सशङ्खचक्रो हरिः इति न वदामि, केवलं हरिः इति वदामि। एकः चिन्तयति विष्णुः इति, अपरः चिन्तयति ईश्वरः इति, अपरः अन्यत् चिन्तयति। हरिः इति शब्दस्य प्रायेण 15 विभिन्न अर्थाः सन्ति। कपिः इत्यपि अर्थः अस्ति हरिः इत्यस्य। तर्हि यदि हरिः इति अहं हरिं पूजामि, ओ भवान् प्रतिदिनं मर्कटं पूजयति, नास्ति। तर्हि कं पूजयामि? सशङ्खचक्रं हरिं पूजयामि, अहं विष्णुं पूजयामि इति अर्थः सिद्ध्यति। यत्र पदस्य भिन्न अर्थाः भवन्ति, अनेके अर्थाः, तदानीं मया व्यपदिष्टः अर्थः अयमेव इति दर्शयितुं तत्र पूर्वम् एड्जेक्टिव्स् रूपेण अहं स्थापयामि सशङ्खचक्रो हरिः। यदि तत्र ईश्वरः इति स्यात् तर्हि गजचर्माम्बरधरः हरिः इति वदामि स्म। यदि तत्र कपिः इत्यर्थः तर्हि वृक्षात् लङ्घनकरः हरिः इति किमपि वदामि स्म, प्रायेण लङ्घनं यः करोति इति रूपेण। एवं व्यङ्ग्यार्थः इति कथ्यते। तत्तु व्यङ्ग्यार्थः इत्यस्य विडम्बनार्थम् इति नार्थः, हासार्थम् इति नार्थः। अनेक अर्थं यत्र वाक्यं बुध्यते तत्र अयमेव अर्थः इति दर्शयितुम् उच्यते खलु, तादृशः व्यङ्ग्यार्थः इति उच्यते। किमर्थम् एवम् अर्थस्य विषये उक्तमत्र इति चेत् तत्र पश्यन्तु, वाच्यार्थम् उपाधिसहितं तस्य अर्थम् इदानीम् अवगम्यते। अयो दहति, पुनश्च आगतम् अयसः दहनं। किम् अयो दहति इत्यस्य कः अर्थः? अयः दहति, कः अर्थः अयः दहति? दहति मीन्स burning. What is burning? I have told no earlier. Iron. That iron ball I have shown. Ayo dahati. So किं दह्यते तत्र याथार्थेन? अयः दहति वा? अयसः दह्यमानगुणं नास्ति एव। तर्हि कथं? भवन्तः शाकं दत्तवन्तः, तत्र बहिः स्थापयन्तु ऐरन् राड् इत्यादिकम्, अनन्तरं पश्यन्तु अयः दहति वा न वा इति ज्ञायते। अतः अयः दहति इति वाच्यार्थः। तथा अयसि विद्यमानः अग्निः दहति इति लक्ष्यार्थः। पश्यन्तु, यदि अहं वदामि हे तत्र न गच्छतु, आतपः बहु अस्ति, अधः वयं टैल्स् स्थापितवन्तः, टैल्स् दहति इति वदामः। अथवा नास्ति चेत् हे वेर् स्लिपर्स् एण्ड् गो मैन्, it's very hot now. In Gulbarga it was a condition for us. Okay, so like that we used to say. So actually tiles is not burning, ayaha is not burning. Then who is burning? Ayasi अथवा किमपि पाषाणे विद्यमानः अग्निः दहति इति लक्ष्यार्थः। मया तु लक्षितं किम् अस्ति? अयः दहति इति न, तत्र अग्निः अस्ति, सः अग्निः दहति इति मया लक्षितः अर्थः आसीत्। तद्वदेव तत् त्वम् असि इति आगतम्। तत् इत्यस्य वस्तु इत्युक्तौ ब्रह्म इत्यर्थः। त्वम् इत्यस्य किमपि जीवः इत्यर्थः, अथवा त्वमसि इत्यस्य वाच्यार्थः। तत् किमपि वस्तु त्वमसि। यदि अहं वदामि तत्त्वमसि इति, कस्य अवगमनं भवति? भवन्तः बहिः गत्वा वदन्तु, एवं न कथयतु भवान्, तत्र भेदः नास्ति, तत्त्वमसि। यद्यपि सः संस्कृतं जानाति, तर्हि तत्त्वमसि इत्युक्तौ तत् किं? तत् अहं तत् किं पाषाणं वा, अहम् आसन्दः वा, किम् अहं? तत्त्वमसि इत्युक्तौ कः अर्थः? सामान्यतः वदति कः? अतः तत् त्वमसि इत्यस्य अयमेव अर्थः, दट् इस् यू. That refers to what is the question? That can refer a wall, that can refer a chair, that can refer something else also. But that is referring only that Brahman. That will be understood by our Lakshyartha. Ataha tat ityanena atma, tvam ityanena jivaha, evam jivatmanoho abhedaha iti Lakshyartha drishyate. अतः एव गुरुपसदनं किमर्थम् इति ज्ञातं खलु। अयमात्मा ब्रह्म तत्त्वमसि इत्युक्तं न अवगम्यते, गुरोः उपदेशेन एव ज्ञायते इत्यर्थः। अस्तु, तद्वत् लक्ष्यार्थः वाच्यार्थः। अतः वाच्यार्थम् उपाधिसहितं चैतन्यम् एवम् इदानीम् उक्तमस्ति। यदा वयं सामान्यतः
अयमात्मा ब्रह्म इति वदामः तदानीं केवलम् अवगमनं भवति हिरण्यगर्भः वा ईश्वरः वा प्राज्ञः वा यत्किञ्चित् एव आत्मा अथवा ब्रह्म इति चिन्तयामः परन्तु लक्ष्यार्थं किं भवति उपाधिरहितम् ईश्वरप्राज्ञतैजसादिरहितत्वेन यः शुद्धं तिष्ठति चैतन्यं यत् तिष्ठति तदेव लक्ष्यार्थं भवेत् इत्यर्थः इदानीम् उदाहरणार्थं आनन्दं कुत्र अस्ति तत्र प्रश्न आनन्दं कुत्र अस्ति तत्र उपरि अस्ति सत्यं खलु इदानीं मया इतः गेट् तः मया गम्यते गमनद्वारा गत्वा किञ्चित् अप् अस्ति खलु तत्र हिल् अहं तत्र मया गन्तव्यमस्ति तत्र प्रेमदीप पर्यन्तं गच्छामि अनन्तरं किमपि गणेशस्य देवालयः अस्ति तत्र देवालयस्य निकटं गत्वा एवं नमस्कारदेहं करोमि इतोपि अग्रे गन्तव्यम् अहं दृष्टवान् खलु पाहि माम् इति कृत्वा गच्छामि तर्हि दर्शनं न भवति तद् वृद्धाः तथैव कुर्वन्ति खलु तिरुपतिं गत्वा तावत्पर्यन्तम् आगन्तुं न शक्नोमि वेङ्कटेश्वर पाहि माम् इति अधः एव स्थित्वा तद्वदेव किं भवति वाच्यार्थः इत्युक्तौ लक्ष्यं न लक्षितं तिरुपतिं गत्वा वेङ्कटेशस्य दर्शनं विना आगतवान् इति भवति अतः यदि वेङ्कटेशस्य निकटं गन्तव्यं तर्हि गर्भगृहस्य अन्तः एव गन्तव्यं भवति तद्वदेव तत्त्वमसि इत्यनेन केवलम् उपाधिसहितस्य एव हिरण्यगर्भस्य अवगमनं यदा लक्ष्यार्थं किं बोध्यते उपाधि इत्यादि रहितं शुद्धं चैतन्यं बोध्यते इति किमर्थम् एतद् उक्तम् इत्युक्तौ अग्रे भवतां प्रश्नाः आगच्छन्ति तदानीं पुनः स्मारयामि एतदहम् अस्तु अग्रे इदानीं जीवात्मा and परमात्मा both of them are same yes इदानीम् अज्ञानस्य विचारे अज्ञानस्य विषयः अवगतः अज्ञानम् इत्युक्ते द्विविधं व्यष्टि समष्टि इत्यादिकं कथम् उपाधिरूपेण कार्यं कुर्वन्ति इत्यादिकं ज्ञातम् इदानीं किमर्थम् अयं विचारः अज्ञानेन एव सृष्टिः इति उक्तम् अज्ञानम् इत्युक्तौ माया इत्यर्थः पुनः पुनः स्मारयामि मायया एव सृष्टिः इति उक्तमस्ति अज्ञानमेव माया तर्हि माया कथं सृज्यते चैतन्यस्य उपकरणं नास्ति स्मरन्तु मायायाः उपकरणं भवितुमर्हति खलु एवम् अतः मायायाः शक्तिद्वयं वर्तते एकम् आवरणम् अपरः विक्षेपः इति कथ्यते आवरणम् इत्यस्य आवृत्य तिष्ठति इति आवरणं सर्वम् आवृत्य तिष्ठति इति आवरणं यथा परिच्छिन्नः मेघः एतत् सम्यक् शृण्वन्तु परिच्छिन्नः मेघः अपरिच्छिन्नं सूर्यमण्डलं नयनपथ पिधायकतया आच्छादयति तथा अज्ञानं परिच्छिन्नमपि अपरिच्छिन्नम् असंसारिणं चैतन्यं बुद्धेः पिधायकतया आच्छादयति तत्र चित्रं पश्यन्तु सूर्यमण्डलम् अस्ति ह्यः उक्तं सूर्यमण्डलं कति बृहदस्ति इत्युक्तौ कथमस्ति सूर्यमण्डलं न सूर्यमण्डलस्य निकटस्थग्रहमपि गन्तुं न शक्नुमः वयं तावदस्ति सूर्यमण्डलम् अत्र विद्यमानः कश्चन मेघः आच्छादयति इत्युक्तौ कथं सत्यं खलु न आच्छादयति मेघः अस्माकं नयनपथ इत्युक्तौ मार्गः इत्यर्थः इदानीं पश्यन्तु तत्र अस्ति भवन्तः फोन् स्वीकुर्वन्तु हस्ते तत्र कथमस्ति तत्र एकं स्क्रीन् दृश्यते भवतां कृते बहु बृहदस्ति एतत् फोन् एवं स्वीकरोतु इदानीं पश्यतु द्रष्टुं शक्नुवन्ति वा भवन्तः तत् स्क्रीन् तर्हि एतत् फोन् स्क्रीन् अपेक्षया बहु बृहदस्ति वा नास्ति तर्हि कथं तत् आच्छादनं करोति इत्युक्तौ स्क्रीन् यदस्ति तत्र तस्य आच्छादनम् इदं फोन् न करोति मम दृष्टेः पथं दृष्टेः मार्गम् आच्छादयति तथैव सूर्यमण्डलं मेघः न आच्छादयति अस्माकं दृष्टिपथम् आच्छादयति अतः वयं सूर्यं द्रष्टुं न शक्नुमः तद्वदेव अज्ञानमपि परिच्छिन्नं यथा मेघः तथा अज्ञानं परिच्छिन्नं बहु लघु अस्ति परन्तु कथं तर्हि चैतन्यस्य आवरणं करोति यदि तदेव तद्दिने ओब्बट्टु विषये उक्तवान् आसं खलु तत्र अन्तः विद्यमानं लघु भवति बहिः विद्यमानं बृहत् भवति अतः अन्तः कर्तुं शक्यते यदि अन्तः विद्यमानं बृहत् बहिः विद्यमानं लघु चेत् कथं न शक्यते खलु अतः एव अज्ञानं बहु लघु इति वदन्ति परिच्छिन्नम् इति आत्मा तु बृहत् सः अणुः अपि स्थूलः अपि इत्यादिकम् उक्तं भवन्तः जानन्ति अतः कथम् असंसारिणम् अपरिच्छिन्नं चैतन्यं कथं पिधानं करोति आच्छादयति इत्युक्तौ
नास्ति नास्ति चैतन्यं न आच्छादयति परन्तु भवतां बुद्धेः विधायकतया कार्यं करोति। बुद्धिः या अस्ति तस्तामेव बुद्धिपथं यथा नयनपथं मेघः आवरणं आवृत्य तिष्ठति तद्वत् बुद्धेः पथं अज्ञानम् आवृत्य तिष्ठति अथवा तत्र गत्वा तिष्ठति मध्ये। अतः एव आत्मनः ज्ञानं न शक्यते सुलभतया इत्यर्थः। अतः अयमेव आवरणमिति कथ्यते। इदमेव आवरणशक्तिः। यथा मन्यते निष्प्रभं चातिमूढः तथा बद्धवद्भाति यो मूढदृष्टेः स नित्योपलब्धिस्वरूपोऽहमात्मः। सी पश्यन्तु, नित्योपलब्धः अहं, प्रतिदिनम् उपलब्धः अहं, परन्तु नित्योपलब्धि स्वरूपमेव आत्मा अस्मि, परन्तु बद्धवद् भाति अहं चिन्तयामि। I feel that it is, it's bound or tied. That way I'll think. यः मूढदृष्टेः बद्धवत् भाति, यः मूढदृष्टेः, मूढदृष्टि अहं मूढदृष्टिः खलु, अहं मूढः इत्युक्तौ अहं मूर्खः। किमर्थम्? अहम् अज्ञानी इत्यर्थः, बद्धः इति मूढदृष्टिः। मम कृते बद्धवत् चैतन्यमेव इदम् अज्ञानं गत्वा बन्धितमस्ति इति मम कृते भासते, परन्तु अहं नित्योपलब्धिस्वरूपः, सर्वदा सर्वात्मना तत्र तिष्ठामि अहं। भवन्तः ज्ञातुं न शक्नुवन्ति, भवति विद्यमान आत्मा एव अहम् इत्यर्थः। ज्ञातं वा? अग्रे अस्तु, विक्षेपशक्तिः इति भिन्नम् अस्ति। विक्षेपशक्तिविषये वयम् अनन्तरं पश्यामः, किन्तु समयः जातः। इतोपि विक्षेपशक्तेः अनन्तरम् अस्माभिः सृष्टिविषयः अवगन्तव्यः। तदनन्तरम् अन्ये विषयद्वयं मुख्यतया तद् अवगच्छामश्चेत् तत्र समाप्यते। कदा कक्षा पुनः भवन्ति इति पश्यामः। Really thank Ganesh Bhatt. It's really 1 week continuous useful expositions on Advaita. Saptavasara Paryantam. सप्तदिनपर्यन्तं बहु सम्यक् ज्ञानं बोधितवान्। सर्वे सर्वं नाम्ने सर्वेषां अस्तु अस्तु चिन्ता नास्ति। and looking forward for serving. What is it? Sir, Thankful, grateful. Oh, thank you. धन्यवादः। एतादृशं लभ्यते चेत् अहं कक्षाद्वयं स्वीकरोमि पुनः। Along with knowledge, Sanskrit also includes so much fluency and so much clear explanation. We have really understood so much about Advaita. Correct. Enjoy. Thank you. Next Monday onwards, Reverend Murthyana will take the sessions. So already many brothers and sisters have given questions. I request others also to send more questions. Anybody of you can send more also, so that we can hold it for 1 full week. It's a prayer. Shanti, Shanti, Shanti.